शृणोति वा? श्रूयते। श्रीगुरुभ्यो नमः। स्वतन्त्रो भगवान् विष्णुः निर्दोषाखिल सद्गुणः। किं तत्स्वरूपं तत् स्वतन्त्रप्रमेयम्? इदानीं स्वतन्त्रम् अस्वतन्त्रं च प्रमेयं द्विविधं मतम् इति अत्र स्वतन्त्रतत्त्वम् अस्वतन्त्रतत्त्वम् इति द्विविधं तत्त्वं वर्तते इति उक्तम्। तत्र स्वतन्त्रतत्त्वस्य आदौ किमस्ति? स्वतन्त्रतत्त्वमस्ति। तत्र स्वतन्त्रप्रमेयम् यदस्ति तस्य स्वरूपं किम् इत्युक्ते तत्र वदति स्वतन्त्रो भगवान् विष्णुः निर्दोषाखिल सद्गुणः। निर्दोषाखिल सद्गुणः भगवान् विष्णुः स्वतन्त्रः। अत्र श्रीनाथतीर्थटीका अस्ति निर्दोषेत्यादि विशेषणेनैव विष्णोः स्वातन्त्र्यस्य उपपादितत्वात्। इदानीं निर्दोषाखिल सद्गुणः इति विशेषणेनैव विष्णुः स्वतन्त्रः इति उपपादनं कर्तुं शक्यत्वात् तत्र भगवान् इति किमर्थम् उक्तम्? तदर्थं तत्र टीकायामस्ति भगवान् इति पूजार्थं। गौरवार्थे तत्र भगवान् इत्यस्ति। तेन किं साधयितुं किमपि नेच्छन्ति आचार्यः, केवलं तत्र पूजार्थे गौरवार्थे तत्र भगवान् इति उक्तम्। तत्र विष्णु स्वातन्त्र्यमस्ति इति उपवादनाय निर्दोषाखिल सद्गुणः इति विशेषणम्। अखिलाश्चते निर्दोषाखिल सद्गुणः इति अस्ति। निर्दोषश्चासो अखिल सद्गुणश्च इति विग्रहः। अत्र विशेषणद्वयमस्ति, निर्दोषत्वम् अखिलसद्गुणत्वम् इति। अनेन विशेषणद्वयेन विष्णौ स्वातन्त्र्यमस्ति इति वयं ज्ञातुं शक्नुमः। ये इदं नाङ्गीकुर्वन्ति, ये विष्णौ निर्दोषत्वं वा अखिलसद्गुणत्वं वा नास्ति इति ये अङ्गीकुर्वन्ति, तेषां प्रति आगमस्य प्रमाणत्वेन निरूपणं कृत्वा विष्णो निर्दोषत्वम् अखिलसद्गुणत्वम् अस्ति इति प्रतिपादनीयम्। तदेव यस्य तु द्वयमपि असिद्धं तं प्रति आगमः दर्शनीयः। किम् आगमः? य आत्मा अपहतपाप्मा। अत्र अपहतपाप्मा इति पाप्मानि नाम दोषाः, अपहतपाप्मा नाम दोषरहितः निर्दोषः इति भवति। निरनिष्ठो निरवध्यः, तत्रापि अवध्यत्वं नाम दोषः, दोषरहितः इत्यर्थः। तथैव गुणाश्रुताः सुविरुद्धाश्च देवे सन्ति इत्यपि आगमः। विरुद्धाः अपि गुणाः परमात्मनि भवन्ति इत्यागमः। तेन किं सिद्ध्यति? निर्दोषत्वम् अखिलसद्गुणत्वं परमात्मनि अस्ति इति आगमप्रमाणेन साधयितुं शक्नुमः। तेन इत्थं कथनेन केचन किं कुर्वन्ति? स्वतन्त्रम् अस्वतन्त्रम् इति तत्त्वद्वयम् अङ्गीकुर्वन्ति, परन्तु तत्र स्वतन्त्रः कः? शिवः स्वतन्त्रः, शक्तिः स्वतन्त्रा, स्कन्दः, सूर्यः, गणेशः इत्यादयः स्वतन्त्राः, अन्ये परतन्त्राः इति वदन्ति। तदेव तत्र श्रीनाथतीर्थटीका उक्तं 274। अनेन नाम विष्णोः स्वातन्त्र्यवचनेन मात्र साक्षात् स्वतन्त्रो भगवान् विष्णुः निर्दोषाखिल सद्गुणः इति विष्णोः एव स्वातन्त्र्यम् अस्ति इति वचनेन किं निरस्तं भवति? केचन शाक्त्यादीनां शिवशाक्त्यादीनां
स्वातन्त्र्यम् अङ्गीकुर्वाणाः निरस्ताः भवन्ति। तत्र आदिपदेन शाक्यादीनाम् इत्यादिपदेन केषां ग्रहणं? प्रधान स्कन्द सूर्य गणेशादीनां ग्रहणम्। तेषामेव स्वातन्त्र्यम् अस्ति। स्वतन्त्रतत्त्वं नाम शिवः इति केचन के इति चेत् अङ्गीकुर्वाणाः इस् इक्वल् टु पाशुपत शाक्त साङ्ख्यादयः। प्रधानं तत्त्वमेव स्वतन्त्रतत्त्वम् इति साङ्ख्याः वदन्ति। प्रधानं नाम प्रकृति, प्रकृति एव स्वतन्त्रतत्त्वम् इति साङ्ख्याः वदन्ति। प्रकृतिः कर्त्री, पुरुषस्तु पुष्करपलाशवन् निर्लेपः इति ते वदन्ति। अत्र प्रधानतत्त्वं प्रकृतितत्त्वमेव स्वतन्त्रतत्त्वम् इति साङ्ख्याः वदन्ति। शिवः एव स्वतन्त्रतत्त्वम् इति पाशुपताः वदन्ति। शक्तिः एव स्वतन्त्रतत्त्वम् इति शाक्ताः वदन्ति। एते सर्वेपि निरस्ताः भवन्ति। तदेव अनेन स्वतन्त्रपरतन्त्रभेदम् अनेन स्वतन्त्रपरतन्त्रभेदमङ्गीकृत्यापि केचन स्वतन्त्रं परतन्त्रम् इति तत्तद्वैविध्यम् अङ्गीकुर्वन्त्यपि स्वतन्त्रं तत्त्वं शिवः शक्तिः इत्यादि वदन्ति। तेऽपि अनेन विष्णोः एव स्वतन्त्रतत्त्वकथनेन तेऽपि निरस्ताः। अतः किमभूत्? स्वतन्त्रो भगवान् विष्णुः निर्दोषाखिल सद्गुणः। तत्र विष्णुः स्वतन्त्रः चेत् विष्णोः अन्ये ये सन्ति ते परतन्त्रः इति तत्र तु वाक्यशेषः। विष्णोः अन्यत् परतन्त्रं, विष्णुभिन्नं यत् सर्वमस्ति तत्सर्वमपि परतन्त्रम् इति वाक्यशेषः, वाक्यपूरणं तत्र कर्तव्यम्। तत्र पूर्वं तत्र किमुक्तं? स्वतन्त्रं परतन्त्रं च प्रमेयं द्विविधं मतम् इति द्विविधम् इति पदप्रयोगः कृतः। द्वे इति किमर्थं नोक्तं? स्वतन्त्रं परतन्त्रं च प्रमेये द्वे इत्येव। द्वे इति किमर्थं नोक्तं? द्विविधम् इति किमर्थम् उक्तम् इति अत्र वदन्ति। द्विविधं नाम द्विप्रकारेण इत्यर्थः। तदेव तत्र द्विविधम् इत्युक्ते स्वतन्त्र परतन्त्र प्रमेयोः अवान्तरभेदोऽस्ति इति सूचना सूचितम्। तत्र द्विविधप्रकारेण नाम द्विविधं नाम किं द्विप्रकारेण। अत्र स्वतन्त्रतत्त्वं स्वतन्त्रं स्वतन्त्रमिति द्विप्रकारेण तत्त्वम् अस्ति इति उक्तम्। तत्र द्विप्रकारेण इति यदा उच्यते तदा तत्र प्रकारत्वं यदस्ति तद् उक्तं। अतः यदा प्रकारत्वं तत्र नाम प्रकारत्वं यदा अस्ति, यदा भवति प्रकारत्वम् इति चेत् यदा स्वस्य प्रकारत्वस्य आश्रयः यः अस्ति तस्मिन् इतोपि अवान्तरभेदाः भवन्ति चेदेव प्रकारत्वेन निरूपणं कर्तुं शक्नुमः। प्रकारत्वेन निरूपणं कदा कर्तुं शक्यते? यदा तत्प्रकारत्व आश्रयः यः अस्ति पदार्थः तस्मिन् इतोपि अवान्तरभेदाः भवन्ति चेदेव प्रकारत्वेन निरूपणं कर्तुं शक्नुमः। तत्र तदेव उक्तं श्रीनाथटीकायां 275 यद्वा इति। परीक्षकैः तत्रैव हि प्रकारपुरस्सरेण विभागः क्रियते यत्र प्रकारिणां बहुत्वेन विभागः कर्तुं न शक्यते। अतः ये परीक्षकाः नाम ये परीक्षां कुर्वन्ति नाम विभागादिकं कुर्वन्ति प्रकारपुरस्सरेण यत्र विभागं कुर्वन्ति इति चेत् यत्र प्रकारिणां बहुत्वेन विभागः कर्तुं न शक्यते। प्रकृते किं कुर्वन्ति? कर्तुं शक्यते इति वक्तव्यं, कर्तुं न शक्यते न। प्रकृते इदानीं प्रकारपुरस्कारेण दैविध्यकथनेन
इदानीं किम् उक्तं द्विविधम् इत्युक्तं द्विविधं नाम द्विप्रकारेण इति तच्च प्रकारपुरस्सरेण वैविध्यं कथितमिति कृत्वा प्रकारिबहुत्वं नाम स्वतन्त्रत्वस्य अस्वतन्त्रत्वस्य बहुत्वं प्राप्तं तथा च वैविध्यकथनेन नाम द्विविधम् इति कथनेन प्रकारिणां नाम प्रकारस्वतन्त्रत्वं तस्याश्रयः स्वतन्त्रं यदस्ति तत्त्वं तस्य अस्वतन्त्रत्वं तस्याश्रयः यदस्य अस्वतन्त्रतत्त्वं तस्य बहुत्वम् अस्ति इति ज्ञातुं शक्यते। तथा च अस्वतन्त्रतत्त्वस्य इतोपि अवान्तरभेदाः सन्तीति कारणेनैव अग्रिमे श्लोके द्विविधं परतन्त्रं च भावाभावौ इति ऋतः इत्युक्तम्। तथा च परतन्त्रम् इतोपि अवान्तरभागविशिष्टमस्ति। किं तत् भावः अभावः इति परतन्त्रस्य इतोपि विभागाः सन्ति। तथा च आदौ स्वतन्त्रम् अस्वतन्त्रम् इति दैविध्यम्। उक्तमिति कारणेव अनयोः अपि विभागाः सन्ति इति सूचितम्। अतः अग्रे अस्वतन्त्रतत्त्वस्य अवान्तरविभागाः भवन्ति इति सूचितं भवति द्विविधम् इति कथने। अन्यथा द्वे इत्येव द्विशब्दस्य एव प्रयोगः स्यात् तथा न द्विविधम् इत्युक्तं तस्य अयम् अभिप्रायः। तथा च अवान्तरभेदः उभयोः अपि तत्त्वयोः अस्ति चेत् तथा च स्वतन्त्रतत्त्वस्यापि अवान्तरभेदः अस्ति वा इति चेत् तत्र उक्तं न तत्र स्वतन्त्रप्रमेयम् एकमेव इत्युक्तम्। तत्र एकवचनप्रयोगेन स्वतन्त्रो भगवान् विष्णुः इति एकवचनप्रयोगेन स्वतन्त्रतत्त्वे अवान्तरभेदः नास्ति इति सूचितम्। तथा च किम् अवशिष्टम् अस्वतन्त्रतत्त्वम्। अस्वतन्त्रतत्त्वे इतोपि अवान्तरविभागाः सन्ति इति द्विविधम् इति पदप्रयोगेन तत्र सूचितम् आचार्यैः। अवगतं खलु? आचार्य अधिष्ठानस्य को आवश्यकता अस्ति आचार्य मम न अवगतम्। किं किम्? पूर्वं तत्र भ्रान्त्यादि उक्तं तत्र अधिष्ठानस्य को आवश्यकता तस्य तत्र नाम शुक्तिरजतादौ अधिष्ठानम् अस्ति एव इति केषाम् आक्षेपः अस्माभिः किमर्थं तत्र अधिष्ठानस्य आवश्यकता नास्ति इति उक्तं? न ते वदन्ति। ते किं वदन्ति भ्रान्तिबाधयोः निरूपणार्थं वयं किं वदामः भ्रान्तिबाधयोः निरूपणार्थमपि अधिष्ठानस्य अपेक्षा अस्ति एव। तथा च उदाहरणार्थम् इदं रक्तमिति भ्रान्तिः भवति चेत् तत्र अधिष्ठानं शुक्तिः भवेदेव। कस्मिंश्चित् पदार्थे एव अन्यस्य पदार्थस्य आरोपः कर्तुं शक्यते। अच्छा भ्रान्तिबाधयोः निरूपणार्थमपि अधिष्ठानस्य अपेक्षा अस्ति तद् अधिष्ठानमेव प्रमेयं भवति। तथा च कदाचित् अयं घटः इति यत् प्रत्यक्षमस्ति तत् भ्रमा अस्ति इति वदामः चेदपि भ्रान्तिबाधयोः निरूपणम् आश्रयेण विना अधिष्ठानेन विना कर्तुं न शक्यते। अच्छा तदधिष्ठानम् आश्रय एव प्रमेयं भवतु इति वदामः। तदा सा वदति भ्रान्तिबाधयोः निरूपणार्थम् अधिष्ठानस्य अपेक्षा भवेदेव इति नास्ति। अधिष्ठानं विनापि भ्रान्तिः निरूपयितुं शक्यते। यथा केषोण्ड्रादिकभ्रमस्थले तत्र किमपि अधिष्ठानं नास्ति तथा च केषोण्ड्रादिकं पदार्थः यदस्ति तत्तु भ्रमः एव खलु इति चेत् तदर्थम् उत्तरं तत्र तेजो सौरतेजः एव तत्र अधिष्ठानमस्ति। अधिष्ठानं विना तत्रापि केषोण्ड्रादिकभ्रमः न भवति इति उत्तरं दत्त्वा तथा च तात्पर्यं किम् अधिष्ठानं विना भ्रान्तिबाधयोः निरूपणं न शक्यते इति कारणेन भवान् सर्वमपि प्रत्यक्षं भ्रमः इति वदति चेदपि भ्रमस्य अधिष्ठानं कश्चित् अपेक्षते एव तत् प्रमेयम् इति सिद्ध्यति इति अस्माकम् उत्तरम्। नाम अस्माकं पक्षः तु अधिष्ठानस्य आवश्यकता सर्वत्र अस्ति इति अस्माकं पक्षः। आम् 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 आम्। आचार्य अत्र नाम तत्र बहु कन्फ्यूजन् अस्ति। तत्र सामान्यप्रकरणे तत्र जातिश्च उपाधि इति अस्माभिः तत्र पदार्थसङ्ग्रहग्रन्थे निरूपितं। नाम
तत्र तत्र जाति नाम किम् आचार्य? तत्र यथा सर्वम् एका अनेका गता तत् नैयायिका तथा तु अस्माभिः तत्तु न अङ्गीकृतं। नाङ्गीकृतम्। किं तथा च? तदहं पश्यामि एकवारं, प्रायः वर्णादिविषये उक्तं वा किमपि पश्यामि, अहं विस्मृतवान्। तत् ग्रन्थस्यापि नाम तत्र मया यद् मन्त्रालयं प्रति गतं तत्र पदार्थसङ्ग्रहः इति विजेन्द्रतीर्थ श्रीमच्चरणैः कृतः इति तत्र नाम आमिति इदानीं नूतनः कश्चन विजेन्द्रतीर्थकृतः पदार्थसङ्ग्रहः उपलब्धः अस्ति। तद् लभ्यते चेत् इतोपि स्पष्टता भवति। ओहो। परन्तु यत् तत्र नाम PDF अस्ति पद्मनाभसूरि इत्यादिकं तत्रापि नाम प्रतिग्रहणं पश्यामः चेत् विजेन्द्रतीर्थानामेव प्रतिग्रहणम् इति मया चिन्तितं तत्र अस्ति इति। न तत्र तु न, तैः एव कृतं, मूलमपि तेषामेव, आख्यानमपि तेषामेव अस्ति। ओहो तथा वा? इदं तु प्रत्येकं ग्रन्थः, स्वतन्त्रग्रन्थः। धन्यवादः आचार्य, नमस्कारः। अस्तु तर्हि अद्य पाठसमाप्तिं कुर्मः। नमस्कारः। नमस्ते नमस्ते आचार्य।